అందరికీ నమస్కారం. సౌందర్యలహరిలోని ద్వితీయ భాగమైన సౌందర్యలహరి 42వ శ్లోకం నుండి 100 శ్లోకాల వరకు విందాం. గతైర్మాణిక్యత్వం గగనమణిభిः సాంద్రఘటితం కిరీటం తే హైమం హిమగిరిసుతే కీర్తయతి యః స నీడే యాచ్చురనశబలం చంద్రశకలం ధనుషౌనాసీరం కిమితి న నిబధ్నాతి దిశనాం ధనోతు ధ్వాంతం నస్తులితదళితేందీవరవనం ఘనస్నిగ్ధశ్లక్ష్ణం చికురనికురుంబం తవ శివే యదీయం సౌరభ్యం సహజముపలబ్ధుం సుమనసో వసంత్యస్మిన్ మన్యే వలమథన వాటీ విటపినాం తనోతు క్షేమం నస్తవ వదన సౌందర్యలహరీ పరివాహస్రోతః సరణిరివ సీమంత సరణి వహంతి సింధూరం ప్రబల కబరీ భారతిమిరా ద్విషాం బృందైర్బందీకృతమివ నవీనార్కకిరణం అరాలై స్వాభావ్యాదలికలభసశ్రీబిరలకై పరీతం తే వక్త్రం పరిహసతి పంకేరుహరుచిం ధరస్మేరే యస్మిన్ దశనరుచి కింజల్కరుచిరే సుగంధౌ మాద్యంతి స్మరదహన చక్షుర్మధులిహా లలాటం లావణ్యద్యుతి విమలమాభాతి తవయా ద్వితీయం తన్మన్యే మకుటఘటితం చంద్రశకలం విపర్యాసన్యాసాదుభయమపి సంభూయ చ మిదా సుధాలేపస్యూతి పరిణమతిరాకాహిమకరా భ్రువౌ భుగ్నే కించిత్ భువనభయభంగవ్యసనిని త్వదీయే నేత్రాభ్యాం మధుకరరుచిభ్యాం ధృతగుణం ధనుర్మన్యే సవ్యేతరకరగృహీతం రతిపతే ప్రకోష్ఠే ముష్టౌ చ స్థగయతి నిగూఢాంతరముమే అహస్సూతే సవ్యం తవ నయనమార్గాత్మకతయా త్రియా మాం వామంతే సృజతి రజనీనాయకతయా తృతీయా తే దుష్టిర్ధరదళితహేమాంబుజరుచి సమాదత్తే సంధ్యాం దివసనిశయోరంతరచరీం విశాలా కళ్యాణి స్ఫుటరుచిరయోధ్యాకువలయై కృపాధారాధారా కిమపి మధురా భోగవతికా అవంతి దృష్టిస్తే బహునగర విస్తార విజయా ధ్రువం తత్తన్నామ వ్యవహరణ యోగ్యా విజయతే కవీనాం సందర్భస్తబకమకరందైకరసికం కటాక్షవ్యాక్షే ప్రభ్రమరకలభౌ కర్ణయుగలం అముంచంతౌ దృష్ట్వా తవ నవరసాస్వాదతరళా వసూయా సంసర్గాదలికనయనం కించిదరుణం శివే శృంగారార్ధా తదితరజనే కుస్సనపరా సరోషా గంగాయాం గిరిశచరితే విస్మయవతి హరాహిభ్యో భీతా సరసిరుహ సౌభాగ్యజననీ సఖీషు స్మేరా తే మయి జనని దృష్టిः సకరుణా ते కర్ణాభ్యర్ణం గరుత ఇవ పక్ష్మాని దదతి పురాంబేత్తుచ్చిత్త ప్రశమరస విద్రావణ ఫలే ఇమే నేత్రే గోత్రాధరపతి కులోత్తం సకలికే తవా కర్ణా కృష్ణా స్మరశర విలాసం కలయత విభక్తత్రైవర్ణ్యం వ్యతికరితలీలాంజతనయా విభాతి త్వన్నేత్రత్రితయమిదమీశానదయతే పునఃస్రష్టుం దేవాన్ ద్రుహిణ హరిరుద్రానుపరతాన్ రజసత్వం బిభ్రత్తమ ఇతి గుణానాం త్రయమివ. पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः न दर्शो न गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थानामुपनयसि सम्भेदमनघम्। निमिषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये। त्वदुन्मेषा ज्ञातुं जगदिदमशेषं प्रलयता परित्रातुं शङ्के परिहृतनिमेषास्तव दृशा। तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा शफरिका। इयं च श्रीद्भत्तच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति। दृशाद्रागी यस्या धरिदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे। अनेनायां धन्यो भवति न च तेहानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरा। हरालं ते पालीयुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम्। तिरच्चिन्नो यत्र श्रवणपथमुल्लङ्घ्य विलसा न पाङ्गव्यासङ्गो दिशति शरसन्धानदिशनां। स्फुरद्गण्डाभोगा प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मदरथं। यमारुह्यद्रुह्यत्यवनिरतमर्केन्दुचरणं महावीरो मारप्रमथपतये सच्चितवते। सरस्वत्या सूक्तिरमृतलहरिकौशलहरि पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलम्। चमत्काराश्लाघी चलितशिरसकुण्डलगणो जनत्कारैस्तारै प्रतिवचनमाचष्ट इव ते। असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमास्माकमुचितं। वहन्नन्तर्मुक्ता शिशिरतरनिःश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्ता मणिधरा। प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचे प्रवेक्षे सादृश्यं जनयतु फलं विद्रुमलता। न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोरनामासिदति रसतया चञ्चुजडिया। अतस्ते शीतांशोरमृतलहरि मम्लरुचया पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकतया। विश्रान्तं पत्युर्गुणगणाकताम्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनाया स्फटिकदृशदच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् प्रहृतशिरस्त्रैकविचिभिः निवृत्तैश्चण्डाशत्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबला। विपञ्च्या गायन्ति विविधमपदानं पशुपते त्वया रब्धे वक्तुं चलितशिरसा साधुवचने। तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निजुलयति चोलेन निभृतम्। कराग्रेण स्पृष्टं तुहिनगिरिनावत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया। करग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमस्तव चुबुकमौपम्यरहितम्। भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा दत्ते मुखकमलनालाश्रियमियं। स्वतः श्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका। गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानत्तप्रगुणगुणसङ्ख्या प्रतिभुवा। विराजन्ते नानाविधमधुररागाकरभुवं तयानां ग्रामाणां स्थितिनियमसीमान इव ते। मृणाली मृद्वीनां तव भुजलतानां चतुसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्तौति वदनै। न केभ्यः सन्त्रस्यन् प्रथममदनादन्दकरिपो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया। नखानामुद्योतैर्नवनलिनरागं विहसतां करानं ते कान्तिं कथय कथयामा कथमु मे। कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडलक्ष्मीचरणतललाक्षारसचनं। समं देवी स्कन्दद्विपवदनपितं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्नुतमुखं। यदालोक्याशङ्काकुलितहृदयो हासजनका स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति। अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसिना। पिबन्तौ तौ यस्मादविदितवधूसङ्गरसिकौ कुमारावत्यापि द्विरवदनक्रौञ्चदलनौ। वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः समारब्धं मुक्तामणिभिरमलां हारलतिकां। कुचाभोगो बिम्बाधररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितु कीर्तिमिव ते। तव स्तन्यं मन्ये धरणिधरकन्ये हृदयथा पयःपारावारा परिवहति सारस्वतमिव। दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयः कवयिता। हरक्रोधज्वालावलभिरवलीडेन वपुषा गभीरे तेनाभिसरसीकृतसङ्गो मनसि च। समुत्तस्थौ तस्मादचलतनये धूमलतिका जनास्तां जानीते तव जननि रोमावलिरिति। यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियां। विमर्दादन्योन्यं कुजकलशयोरन्तर्गतं तनुभूतं व्योम प्रविशदिव नाभिं कुहरिणीं। स्थिरो गङ्गावर्तास्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजा। रतेर्लीलागारां किमपि तव नाभिर्गिरिसुते। बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते। निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न मन्मूर्ते नारीतिलकशनक्रैस्त्युट्यत इव। चिरं ते मत्यस्य स्त्रुटिततटिनितीरतरुणा समावस्थास्तें नो भवतु कुशलं शैलतनये। कुचौ सद्यः सिद्ध्यत्तटघटितकूर्पासबिधुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा। त्रिधानत्तं देवी त्रिवलिलवलीवल्लिभिरवा। गुरुत्वं विस्तारां क्षितिधरपति पार्वति निजा निताम्बादाच्छिद्य त्वयि हरणरूपेण निदधे। अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्रागर्भस्तगयति लघुत्वं नयति च। करीन्द्राणां शुण्डान् कनककदलीकाण्डपटली मुभाभ्यामुरुभ्यामुभयमपि निश्चित्य भवति। सुवृताभ्यां पत्युप्रणति कठिनाभ्यां गिरिसुते विधिघ्ने जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गे ते विषमविशिको बाढमकृता। यदग्रे दृश्यन्ते दशशरफलापादयुगली नकाग्राच्छाद्माना सुरमकुटशानैकनिशिता। श्रुतीनां मूर्धानो ददति तव यौशेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ। ययोपाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीररुणहरिचूडामणिरुचि। नमो वाकं ब्रूमो नयनरमणीयाय पदयो स्तवास्मै द्वन्द्वाय स्फुटरुचिरसलाक्तकवते। असूयत्यत्यन्तं यदभिहननाया स्पृहयते पशूनामीशानप्रमदवनकङ्केलितरवे। मृषा कृत्वा गोत्रस्खलनमत वैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते। चिरादन्तःशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वानैकिलिकिलितमीशानरिपुना। हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ। वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जय तच्चित्रमिह किम्। पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा बाहुभ्यामुपयमनकाले पुरभिदा। यदा दायान्यस्तं दृशदि दयमानेन मनसा न कैर्नाकास्त्रीणां करकमलसङ्कोचशशिभिः स्तरूणां दिव्यानां हसत इव ते चण्डिचरणौ। फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमन्नाय ददतौ। ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति। तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवकरणचरणश्चरणताम्। पदन्यासक्रीडापरिचयमिवारब्धुमनसा स्खलन्तस्ते केलं भवनकलहंसा न जहति। अतस्तेषां शिक्षां सुभगमणिमञ्जीररनिता चलादाचक्षानं चरणकमलं चारुचरिते। गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृता शिवस्वच्छाया घटितकपटप्रच्छदपटा त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम्। अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशतु फलशोभाकुचतटे। भृशं तन्वी मध्ये पृथुरुरसि जारोह विषये जगत्रातुं शम्भोर्जयति करुणा काञ्चिदरुणा। कलङ्ककस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम्। अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विदुर्भूयो भूयो निबिडयति नूनं तव कृते। पुरा रातेरन्तःपुरमसि ततः स्वच्चरणयो सपर्या मर्यादा तरलकरणानामसुलभा। तदा हेते नीता शतमखमुखा सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरनिमाद्याभिरमरा। कलत्रं वैदात्रं कति कति भजन्ते न कवया श्रियो देव्या को वा न भवति पतिः कैरपि धनैः। महादेवं हित्वा तव सति सती नाम चरमे कुजाभ्यामासङ्गः कुरवत करोरप्यसुलभा। गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनयां। तुरीया कापि त्वं दुरधिगमनिःसीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी। कदा काले मातः कथय कलितालाक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं। प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां। सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शीतलयति रम्येन वपुषा। चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरा परानन्दाभिख्यं रसयति रसं त्वद्भजनवान्। प्रदीपज्वालाभिर्दिवसकरनीराजनविधि सुधासूतैश्चन्द्रोपलजललवैरग्यरचना। स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम्।